पितृस्तोत्रम् अर्चितानाममूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षूणां तथान्येषां तान् नमस्यामि कामदान् मन्वादीनां च नेतारा सूर्याचन्द्रमसोस्तथा तान् नमस्याम्यहं सर्वान् पितॄन्नभ्युदधावपि नक्षत्राणां ग्रहाणां च वायुरग्निर्नभस्तथा द्यावा पृथिव्योस्तथा नमस्यामि कृताञ्जलिः प्रजापते कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभ्यश्च तथा लोकेषु सप्तसु स्वायंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमधारान् पितृगणान् योगमूर्तिर्धरास्तथा नमस्यामि तथा सोमं पितरं जगदामहम् अग्निरूपास्तथैवान्यान् नमस्यामि पितॄन्नहम् अग्निर्सोममयं विश्वं यद एते सतः ये च तेजसि ये चैते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधा भुजः अर्चितानाममूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षूणां तथान्येषां तान् नमस्यामि कामदान् मन्वादीनां च नेतारा सूर्याचन्द्रमसोस्तथा तान् नमस्याम्यहं सर्वान् पितॄन्नभ्युदधावपि नक्षत्राणां ग्रहाणां च वायुरग्निर्नभस्तथा द्यावा पृथिव्योस्तथा नमस्यामि कृताञ्जलिः प्रजापते कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभ्यश्च तथा लोकेषु सप्तसु स्वायंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमधारान् पितृगणान् योगमूर्तिर्धरास्तथा नमस्यामि तथा सोमं पितरं जगदामहम् अग्निरूपास्तथैवान्यान् नमस्यामि पितॄन्नहम् अग्निर्सोममयं विश्वं यद एते सतः ये च तेजसि ये चैते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधा भुजः अर्चितानाममूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षूणां तथान्येषां तान् नमस्यामि कामदान् मन्वादीनां च नेतारा सूर्याचन्द्रमसोस्तथा तान् नमस्याम्यहं सर्वान् पितॄन्नभ्युदधावपि नक्षत्राणां ग्रहाणां च वायुरग्निर्नभस्तथा द्यावा पृथिव्योस्तथा नमस्यामि कृताञ्जलिः प्रजापते कश्यपाय
सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः। नमो गणेभ्यः सप्तभ्यश्च तथा लोकेषु सप्तसु स्वायंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे। सोमधारान् पितृगणान् योगमूर्तिर्धरास्तथा नमस्यामि तथा सोमं पितरं जगदामहम्। अग्निरूपास्तथैवान्यान् नमस्यामि पितॄन्नहम्। अग्निर्सोममयं विश्वं यद एते सतः ये च तेजसि ये चैते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः। तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधा भुजः। अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम्। इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षूणां तथान्येषां तान् नमस्यामि कामदान्। मन्वादीनां च नेतारा सूर्याचन्द्रमसोस्तथा तान् नमस्याम्यहं सर्वान् पितॄन्नभ्युदधावपि। नक्षत्राणां ग्रहाणां च वायुरग्न्योर्नभस्तथा द्यावा पृथिव्योस्तथा नमस्यामि कृताञ्जलिः। प्रजापते कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः। नमो गणेभ्यः सप्तभ्यश्च तथा लोकेषु सप्तसु स्वायंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे। सोमधारान् पितृगणान् योगमूर्तिर्धरास्तथा नमस्यामि तथा सोमं पितरं जगदामहम्। अग्निरूपास्तथैवान्यान् नमस्यामि पितॄन्नहम्। अग्निर्सोममयं विश्वं यद एते सतः ये च तेजसि ये चैते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः। तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधा भुजः। अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम्। इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षूणां तथान्येषां तान् नमस्यामि कामदान्। मन्वादीनां च नेतारा सूर्याचन्द्रमसोस्तथा तान् नमस्याम्यहं सर्वान् पितॄन्नभ्युदधावपि। नक्षत्राणां ग्रहाणां च वायुरग्न्योर्नभस्तथा द्यावा पृथिव्योस्तथा नमस्यामि कृताञ्जलिः। प्रजापते कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः। नमो गणेभ्यः सप्तभ्यश्च तथा लोकेषु सप्तसु स्वायंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे। सोमधारान् पितृगणान् योगमूर्तिर्धरास्तथा नमस्यामि तथा सोमं पितरं जगदामहम्। अग्निरूपास्तथैवान्यान् नमस्यामि पितॄन्नहम्। अग्निर्सोममयं विश्वं यद एते सतः ये च तेजसि ये चैते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः।
तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधा भुजः अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षूणां तथान्येषां तान् नमस्यामि कामदान् मन्वादीनां च नेतारा सूर्याचन्द्रमसोस्तथा तान् नमस्याम्यहं सर्वान् पितॄन्नभ्युदधावपि नक्षत्राणां ग्रहाणां च वायुरग्निर्नभस्तथा द्यावा पृथिव्योस्तथा नमस्यामि कृताञ्जलिः प्रजापते कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभ्यश्च तथा लोकेषु सप्तसु स्वायंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमधारान् पितृगणान् योगमूर्तिर्धरास्तथा नमस्यामि तथा सोमं पितरं जगदामहम् अग्निरूपास्तथैवान्यान् नमस्यामि पितॄन्नहम् अग्निर्सोममयं विश्वं यद एते सतः ये च तेजसि ये चैते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधा भुजः अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षूणां तथान्येषां तान् नमस्यामि कामदान् मन्वादीनां च नेतारा सूर्याचन्द्रमसोस्तथा तान् नमस्याम्यहं सर्वान् पितॄन्नभ्युदधावपि नक्षत्राणां ग्रहाणां च वायुरग्निर्नभस्तथा द्यावा पृथिव्योस्तथा नमस्यामि कृताञ्जलिः प्रजापते कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभ्यश्च तथा लोकेषु सप्तसु स्वायंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमधारान् पितृगणान् योगमूर्तिर्धरास्तथा नमस्यामि तथा सोमं पितरं जगदामहम् अग्निरूपास्तथैवान्यान् नमस्यामि पितॄन्नहम् अग्निर्सोममयं विश्वं यद एते सतः ये च तेजसि ये चैते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधा भुजः अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षूणां तथान्येषां तान् नमस्यामि कामदान् मन्वादीनां च नेतारा सूर्याचन्द्रमसोस्तथा तान् नमस्याम्यहं सर्वान् पितॄन्नभ्युदधावपि नक्षत्राणां ग्रहाणां च वायुरग्निर्नभस्तथा
द्यावा पृथिव्योस्तथा नमस्यामि कृताञ्जलिः प्रजापते कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभ्यश्च तथा लोकेषु सप्तसु स्वायंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमधारान् पितृगणान् योगमूर्तिर्धरास्तथा नमस्यामि तथा सोमं पितरं जगदामहम् अग्निरूपास्तथैवान्यान् नमस्यामि पितॄन्नहम् अग्निर्सोममयं विश्वं यद एते सतः ये च तेजसि ये चैते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधा भुजः अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षूणां तथान्येषां तान् नमस्यामि कामदान् मन्वादीनां च नेतारा सूर्याचन्द्रमसोस्तथा तान् नमस्याम्यहं सर्वान् पितॄन्नभ्युदधावपि नक्षत्राणां ग्रहाणां च वायुरग्न्योर्नभस्तथा द्यावा पृथिव्योस्तथा नमस्यामि कृताञ्जलिः प्रजापते कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभ्यश्च तथा लोकेषु सप्तसु स्वायंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमधारान् पितृगणान् योगमूर्तिर्धरास्तथा नमस्यामि तथा सोमं पितरं जगदामहम् अग्निरूपास्तथैवान्यान् नमस्यामि पितॄन्नहम् अग्निर्सोममयं विश्वं यद एते सतः ये च तेजसि ये चैते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधा भुजः अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षूणां तथान्येषां तान् नमस्यामि कामदान् मन्वादीनां च नेतारा सूर्याचन्द्रमसोस्तथा तान् नमस्याम्यहं सर्वान् पितॄन्नभ्युदधावपि नक्षत्राणां ग्रहाणां च वायुरग्न्योर्नभस्तथा द्यावा पृथिव्योस्तथा नमस्यामि कृताञ्जलिः प्रजापते कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभ्यश्च तथा लोकेषु सप्तसु स्वायंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमधारान् पितृगणान् योगमूर्तिर्धरास्तथा नमस्यामि तथा सोमं पितरं जगदामहम् अग्निरूपास्तथैवान्यान् नमस्यामि पितॄन्नहम् अग्निर्सोममयं विश्वं यद एते सतः ये च तेजसि ये चैते
सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधा भुजः अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षूणां तथान्येषां तान् नमस्यामि कामदान् मन्वादीनां च नेतारा सूर्याचन्द्रमसोस्तथा तान् नमस्याम्यहं सर्वान् पितॄन्नभ्युदधावपि नक्षत्राणां ग्रहाणां च वायुरग्निर्नभस्तथा द्यावा पृथिव्योस्तथा नमस्यामि कृताञ्जलिः प्रजापते कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभ्यश्च तथा लोकेषु सप्तसु स्वायंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमधारान् पितृगणान् योगमूर्तिर्धरास्तथा नमस्यामि तथा सोमं पितरं जगदामहम् अग्निरूपास्तथैवान्यान् नमस्यामि पितॄन्नहम् अग्निर्सोममयं विश्वं यद एते सतः ये च तेजसि ये चैते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधा भुजः अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षूणां तथान्येषां तान् नमस्यामि कामदान् मन्वादीनां च नेतारा सूर्याचन्द्रमसोस्तथा तान् नमस्याम्यहं सर्वान् पितॄन्नभ्युदधावपि नक्षत्राणां ग्रहाणां च वायुरग्निर्नभस्तथा द्यावा पृथिव्योस्तथा नमस्यामि कृताञ्जलिः प्रजापते कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभ्यश्च तथा लोकेषु सप्तसु स्वायंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमधारान् पितृगणान् योगमूर्तिर्धरास्तथा नमस्यामि तथा सोमं पितरं जगदामहम् अग्निरूपास्तथैवान्यान् नमस्यामि पितॄन्नहम् अग्निर्सोममयं विश्वं यद एते सतः ये च तेजसि ये चैते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधा भुजः अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षूणां तथान्येषां तान् नमस्यामि कामदान् मन्वादीनां च नेतारा सूर्याचन्द्रमसोस्तथा तान् नमस्याम्यहं सर्वान्
पितॄन्नभ्युदधावपि नक्षत्राणां ग्रहाणां च वायुरग्निर्नभस्तथा द्यावा पृथिव्योस्तथा नमस्यामि कृताञ्जलिः प्रजापते कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभ्यश्च तथा लोकेषु सप्तसु स्वायंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमधारान् पितृगणान् योगमूर्तिर्धरास्तथा नमस्यामि तथा सोमं पितरं जगदामहम् अग्निरूपास्तथैवान्यान् नमस्यामि पितॄन्नहम् अग्निर्सोममयं विश्वं यद एते सतः ये च तेजसि ये चैते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधा भुजः अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षूणां तथान्येषां तान् नमस्यामि कामदान् मन्वादीनां च नेतारा सूर्याचन्द्रमसोस्तथा तान् नमस्याम्यहं सर्वान् पितॄन्नभ्युदधावपि नक्षत्राणां ग्रहाणां च वायुरग्निर्नभस्तथा द्यावा पृथिव्योस्तथा नमस्यामि कृताञ्जलिः प्रजापते कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभ्यश्च तथा लोकेषु सप्तसु स्वायंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमधारान् पितृगणान् योगमूर्तिर्धरास्तथा नमस्यामि तथा सोमं पितरं जगदामहम् अग्निरूपास्तथैवान्यान् नमस्यामि पितॄन्नहम् अग्निर्सोममयं विश्वं यद एते सतः ये च तेजसि ये चैते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधा भुजः अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षूणां तथान्येषां तान् नमस्यामि कामदान् मन्वादीनां च नेतारा सूर्याचन्द्रमसोस्तथा तान् नमस्याम्यहं सर्वान् पितॄन्नभ्युदधावपि नक्षत्राणां ग्रहाणां च वायुरग्निर्नभस्तथा द्यावा पृथिव्योस्तथा नमस्यामि कृताञ्जलिः प्रजापते कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभ्यश्च तथा लोकेषु सप्तसु स्वायंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमधारान् पितृगणान् योगमूर्तिर्धरास्तथा नमस्यामि तथा सोमं पितरं जगदामहम् अग्निरूपास्तथैवान्यान् नमस्यामि पितॄन्नहम्
अग्निर्सोममयं विश्वं यद एते सतः ये च तेजसि ये चैते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधा भुजः अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षूणां तथान्येषां तान् नमस्यामि कामदान् मन्वादीनां च नेतारा सूर्याचन्द्रमसोस्तथा तान् नमस्याम्यहं सर्वान् पितॄन्नभ्युदधावपि नक्षत्राणां ग्रहाणां च वायुरग्निर्नभस्तथा द्यावा पृथिव्योस्तथा नमस्यामि कृताञ्जलिः प्रजापते कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभ्यश्च तथा लोकेषु सप्तसु स्वायंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमधारान् पितृगणान् योगमूर्तिर्धरास्तथा नमस्यामि तथा सोमं पितरं जगदामहम् अग्निरूपा तथैवान्यान् नमस्यामि पितॄन्नहम् अग्निर्सोममयं विश्वं यद एते सतः ये च तेजसि ये चैते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधा भुजः अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षूणां तथान्येषां तान् नमस्यामि कामदान् मन्वादीनां च नेतारा सूर्याचन्द्रमसोस्तथा तान् नमस्याम्यहं सर्वान् पितॄन्नभ्युदधावपि नक्षत्राणां ग्रहाणां च वायुरग्निर्नभस्तथा द्यावा पृथिव्योस्तथा नमस्यामि कृताञ्जलिः प्रजापते कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभ्यश्च तथा लोकेषु सप्तसु स्वायंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमधारान् पितृगणान् योगमूर्तिर्धरास्तथा नमस्यामि तथा सोमं पितरं जगदामहम् अग्निरूपा तथैवान्यान् नमस्यामि पितॄन्नहम् अग्निर्सोममयं विश्वं यद एते सतः ये च तेजसि ये चैते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधा भुजः अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षूणां तथान्येषां तान् नमस्यामि कामदान्
मन्वादीनां च नेतारा सूर्याचन्द्रमसुस्तथा तान् नमस्याम्यहं सर्वान् पितॄन्नभ्युदधावपि नक्षत्राणां ग्रहाणां च वायुरग्निर्नभस्तथा द्यावा पृथिव्योस्तथा नमस्यामि कृताञ्जलिः प्रजापते कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभ्यश्च तथा लोकेषु सप्तसु स्वायंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमधारान् पितृगणान् योगमूर्तिर्धरास्तथा नमस्यामि तथा सोमं पितरं जगदामहम् अग्निरूपास्तथैवान्यान् नमस्यामि पितॄन्नहम् अग्निर्सोममयं विश्वं यद एते सतः ये च तेजसि ये चैते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधा भुजः।